ओम श्रीगुरुभ्यो नमः। हरि ओम। प्राक्कक्षायां मितेः कथं तत्र प्रवृत्तसामग्री विघटनं कर्तुं वर्तते इति अस्माभिः दृष्टमासीत्। इदानीं तत्रैव निवर्तनायाः कृत्यन्वये सम्बन्धविशेषः कथ्यते इति। नाम लिङ्गर्थनिषेधस्थले लिङ्गर्थभूताया निवर्तन तस्याः लिङ्गर्थभूतायाः निवर्तनायाः कृतौ अन्वये सम्बन्धविशेषः यः वर्तते तादृशसम्बन्धविशेषः कः तत्र च सार्थक्यं किं जलसार्थक्यं कीदृशं भवति इत्यादि विचारः अत्र प्रस्तूयते। तश्च लिङ्गर्थस्य स्वविषयकज्ञानविशेषजन्य अनुमितिजन्य स्वनिरूपितकारणतावच्छेदकीभूत सम्बन्धनाशकालीन अभावप्रतियोगित्वसंसर्गेण आख्यातार्थकृतावन्वयः इति फलितोऽर्थः। प्रथमस्वपदं लिङ्गर्थपरं द्वितीयस्वपदं प्रवृत्तिपरम्। आहत्य अनुमितेः उक्तरीत्या प्रवृत्तिसामग्रीविघटकत्वं प्रतिपादयितुं शक्यते इति पूर्वं दृष्टमस्ति। तस्मात् एतादृशसम्बन्धः अस्माभिर्वक्तुं शक्यते। किं स्वविषयकज्ञानविशेषजन्य इत्येवं प्रथमस्वपदेन लिङ्गर्थः ग्राह्य इति उक्तमस्ति। प्रथमस्वपदं लिङ्गर्थपरं तर्हि निवर्तन कृते निवर्तनालिङ्गर्थः स्वशब्देन निवर्तनविषयकज्ञानविशेषजन्य निवर्तनविषयकज्ञानविशेषः अयमस्मान् निवर्ततामित्याकारक निवर्तन विषय तादृशनिवर्तनविषयीभूत अभावप्रतियोगित्वं निवर्तनविषयीभूत अभावप्रतियोगिभूतकृतिविषयत्वम् इत्येवम् प्रतियोगी कृतिविषयत्वम् इत्येवं रूपेण यद् हेतुज्ञानं वर्तते तत् तादृशज्ञानविशेषः ग्राह्यः व्याप्तिज्ञानं ग्रहीतुं शक्यते। तत्र निवर्तनापि विषयः वर्तते। अयमस्मान् निवर्ततामित्याकारक प्रतारणाद्यजन्यहिताहितोपदेशजनकवृत्ति निवर्तनाविषयीभूत अभावप्रतियोगी कृतिविषयत्वम् इत्येवं रूपेण निवर्तनाविषयकज्ञानविशेषः यः वर्तते तादृशज्ञानविशेषजन्याया अनुमितिः करञ्जभक्षणम् अनिष्टसाधनम् इत्यनुमितिः। अथवा अतिरात्रे अतिरात्रीय यः उपकारः तादृश अतिरात्र उपकारस्थलेपि षोडशिग्रहणम् इष्टसाधनत्व अतिरात्र अनुपकारकमिति वा अनुमितिर्भवतु। अथवा अतिरात्रीयः यः षोडशिग्रहणभिन्न षोडशिग्रहण अजन्यः उपकारः षोडशिग्रहणेतराङ्गजन्यः षोडशिग्रहण इतराङ्गजन्यः इत्याद्यनुमितिर्वा भवतु। तादृश अनुमितिजन्य स्वनिरूपितकारणतावच्छेदिकीभूतसम्बन्धनाशः द्वितीयस्वपदं प्रवृत्तिपरम्। तादृश अनुमितिजन्यः यः प्रवृत्तिनिरूपितकारणतावच्छेदिकीभूतसम्बन्धनाशः पूर्वमयमंशः उक्तः आसीत्। कारणतावच्छेदकसम्बन्धस्य प्रतियोगिसत्त्वे नाशः इत्येवम्। तर्हि इदानीं कारणतावच्छेदिकीभूतसम्बन्धः आसीत् स्वरूपसम्बन्धः। तादृशस्वरूपसम्बन्धस्य नाशः अनेन क्रियते इत्येवम् अस्माभिः प्राक् कक्षायामत्र अस्माभिः दृष्टमासीत्। प्रतिबन्धकसंसर्गाभावस्य अत्यन्ताभावादिरूपस्य नित्यतया इत्येवं तत्र द्वादश अत्यन्त भावः स्वरूपसम्बन्धेन आत्मनि वर्तते। स्वरूपसम्बन्धस्य नाशः अतः स्वनिरूपितप्रवृत्तिनिरूपितकारणतावच्छेदकीभूतः यः सम्बन्धः स्वरूपसम्बन्धः तादृशसम्बन्धस्य नाशः अनुमितिजन्यः अस्ति। अतः अनुमितिजन्यः यः प्रवृत्तिनिरूपितकारणतावच्छेदकीभूतसम्बन्धनाशः तादृशनाशकालीनः यः अभावः तत्कालिकः यः अभावः तत्प्रतियोगित्वम् इत्येवं संसर्गेण तादृश अभावः कः अभावः प्रवृत्त्यभावः।
कारणीभूतसम्बन्धनाशकालीनः अभावो नाम नाशकालिकत्वविशिष्टः अभावो नाम तदुत्तरकाले विद्यमानः कारणतावच्छेदकसम्बन्धः प्रवृत्तिकारणतावच्छेदकसम्बन्धः यदि नष्टः तर्हि प्रवृत्तिसामग्र्याः विघटनं जातमित्यर्थः। तस्मात् तत्र प्रवृत्त्यभावः प्रयुज्यते तत्काले। अतः तादृशनाशकालीनः यः प्रयुक्तः अभावः तत् अभावप्रवृत्त्यभावः वर्तते, तत् प्रतियोगित्वं प्रवृत्तौ अस्ति इत्येवं रूपेण आख्यातार्थकृतावन्वयः लिङ्गर्थस्य निवर्तनायाः कृतवन्वयः एवं संसर्गेण भवति इति फलितः अर्थः। प्रथमस्वपदं लिङ्गर्थपरं, द्वितीयस्वपदं प्रवृत्तिपरमिति अस्माभिर्दृष्टं, सम्बन्धविशेषः अपि दृष्टः। अत्र च दैववशसम्पन्नप्रवृत्तिसामग्र्यत्यन्ताभावकालीन प्रवृत्त्यभावदशायां न कलञ्जं भक्षेदिति प्रयोगापत्तिवारणाय उक्तं सम्बन्धनाशकालीनेति। सार्थक्यं निरूप्यते। सम्बन्धनाशकालीन इत्येतावतः भागस्य का अपेक्षा? तदपेक्षया निवर्तनाविषयीभूत अभावप्रतियोगित्वम् इत्येव सम्बन्धः भवतु इति शङ्का। स्वविषय अभावप्रतियोगित्वमित्येव भवतु इति शङ्कायामुच्यते। दैववशसम्पन्न प्रवृत्तिसामग्री अत्यन्ताभावकालीन प्रवृत्त्यभावदशायां कस्यचित् पुरुषस्य प्राचीनशुभकर्मवशात् जन्मप्रभृति उत्पत्तिप्रभृति तस्य पुरुषस्य उत्पत्तिप्रभृति कलञ्जभक्षणे प्रवृत्तिरेव नासीत् इत्येवं। कलञ्जभक्षणं नैव करोति, इच्छापि नास्ति, नापि करोति इत्येवं तत्र स्थितिरस्ति तस्य पुरुषस्य। अतः तदेव उक्तं दैववशसम्पन्नप्रवृत्तिसामग्र्यत्यन्ताभावः। प्रवृत्तिसामग्र्यत्यन्ताभावः कीदृशः? दैववशसम्पन्नः, नाम दैवाद्वा मानुषाद्वा कारणात्, दैवमित्युपलक्षणं। कारणान्तरेणैव प्राचीनशुभकर्मवशादेव प्रवृत्तिसामग्र्यत्यन्ताभावः जन्मप्रभृत्यस्ति इति। तादृश अभावकालीनप्रवृत्त्यभावदशानां सामग्र्यत्यन्ताभावः नाम इच्छा एव नास्ति, अथवा अनिष्टसाधनत्वं प्राक्प्रभृति वर्तते। अस्माभिः पूर्वं दृष्टं द्वेषः प्राचीन अशुभकर्मवशात् द्वेषो भवति। क्षन्तव्यः, यागादिषु तत्र प्राचीनशुभकर्मवशात् कलञ्जभक्षणादिषु अपि द्वेषः भवितुमर्हति। तर्हि तादृशप्राचीनशुभकर्मवशात् कलञ्जभक्षणादौ यः द्वेषः वर्तते तादृशद्वेषः अस्ति इति कृत्वा तत्र इच्छायाः अभावः, अतः प्रवृत्तिसामग्री अत्यन्ताभावो वर्तते। बलवद् अनिष्टसाधनत्वं वर्तते। कलञ्जभक्षणे द्वेषो नाम कलञ्जभक्षणजन्यनरके द्वेषः अस्ति इति कृत्वा कलञ्जभक्षणे बलवद् अनिष्टसाधनत्वज्ञानम् अस्ति, प्रतिबन्धकज्ञानमस्ति इति वा स्वीक्रियताम्, अथवा इच्छा नास्ति इति। अतः सामग्र्यां कस्यचित् तत्र लोपो जातः इत्येवम्। अतः प्रवृत्तिसामग्री अत्यन्ताभावः दैववशसम्पन्नः अस्ति। तादृश अत्यन्ताभावकालीनः यः प्रवृत्त्यभावः, प्रवृत्तिसामग्री एव नास्ति इति कृत्वा तत्प्रयुक्तः प्रवृत्त्यभावः। अत्र कालीनमिति प्रयुक्तः इति वक्तुं शक्यते। दैववशसम्पन्नः यः सामग्र्यत्यन्ताभावः तत्प्रयुक्तः यः प्रवृत्त्यभावः, सः यत्काले वर्तते तद्दशायामपि न कलञ्जं भक्षयेत् इति प्रयोगः आपद्येत। नाम तं पुरुषं दृष्ट्वा न कलञ्जं भक्षयेत् इति चैत्र न कलञ्जं भक्षयेत् इत्येवं प्रयोगः आपद्येत। किमर्थं? तत्र अन्वयः अबाधितः अस्ति। कलञ्जकर्मिका भक्षणकर्णिका या कृतिः, तस्यां कृतौ निवर्तनाविषयीभूत अभावप्रतियोगित्वं तु वर्तते। अतः तस्याम् अवस्थायां तादृश सर्वस्याप्यर्थस्य अबाधितत्वात् तादृशप्रयोगस्य प्रामाणिकत्वम् आपद्येत इति कृत्वा उच्यते तादृशप्रयोगः आपद्येत, प्रयोगापत्तिः। अतः तद्वारणाय उक्तं सम्बन्धनाशकालीने। अतः तादृशस्वविषयकज्ञानविशेषजन्य अनुमितिजन्यः यः सम्बन्धनाशः तत्प्रयुक्तः, तत्कालीनमित्यस्य तत्प्रयुक्तः यः अभावः इत्येवम्।
तस्मिंस्तु पुरुषे प्रवृत्ति अभावः यः वर्तते सः सम्बन्धनाशप्रयुक्तो नास्ति। अनुमितिजन्यसम्बन्धनाशप्रयुक्तः इति नास्ति। अपि तु दैववशसम्पन्नप्रवृत्तिसामग्र्यत्यन्ताभावप्रयुक्तः वर्तते इति कृत्वा तत्र प्रयोगः वारयितुं शक्यते इत्येवम्। उक्तसम्बन्धो नाम तादृशसम्बन्धनाशप्रयुक्तप्रवृत्त्यभावः इत्यादि यः सम्बन्धः सः सम्बन्धः अत्र बाधितः वर्तते। तेन सम्बन्धेन निवर्तना तत्र बाध्यता अस्ति इत्येवं वक्तुं शक्यते। अतः सम्बन्धघटकीभूतस्य अंशस्य बाधे तेन सम्बन्धेन प्रकारस्यापि तत्र बाधः वक्तुं शक्यते इति कृत्वा बाधितार्थबोधकत्वात् प्रामाण्यं व्यवस्थापयितुं शक्यते इत्यभिप्रायः। अतः नकलञ्जं भक्षेदिति प्रयोगः तादृशपुरुषे वारयितुं शक्यते सम्बन्धनाशकालीने इत्यादिकमुक्त्वा इत्येवम् अभिप्रायः। सम्बन्धनाशकालीनेति यत्र कलञ्जभक्षणम् अत्र एवमपि चिन्तयितुं शक्यते। किमिति चेत् तदर्थं सम्बन्धनाशकालीनपर्यन्तमिति निवेशनीयं वा? निवर्तनायाः स्वप्रयुक्तः यः अभावः स्वप्रयुक्तः यः अभावः तादृश अभावप्रतियोगित्वमिति निवेश्यताम्। तस्मिन् स्थले निवर्तनविषयीभूतः यः अभावः तत्प्रतियोगित्वम् अस्ति चेदपि निवर्तनविषयीभूत अभावप्रतियोगित्वम् इति वर्तते चेदपि निवर्तनप्रयुक्तः यः अभावः तादृश अभावप्रतियोगित्वं तादृश अभावो नास्ति। निवर्तनविषयीभूतः अभावः तत्काले वर्तते चेदपि निवर्तनप्रयुक्तः अभावस्तु नास्ति। अतः निवर्तनप्रयुक्तत्वनिवेशीव वारयितुं शक्यते किल इति चेत् सत्यं शक्यते। तादृशप्रयुक्तत्वमेव अग्रे गत्वा एतावद्रूपं भवति इत्येवं वदामः, अन्यत् किमपि नास्ति। तादृशनिवर्तनस्वप्रयुक्त अभावप्रतियोगित्वम् इति उच्यते चेत् सत्यं तत्रापि वारणं भवति। इदानीं या स्थितिरस्ति दैववशसम्पन्नप्रवृत्तिसामग्र्यत्यन्ताभावः तत्प्रयुक्तः यः प्रवृत्त्यभावः तद्दशायां प्रयोगः आपद्येते इति तद्वारणार्थं स्वप्रयुक्त अभावप्रतियोगित्वमित्युच्यते चेदपि चलति सत्यं। परन्तु तत्र स्वप्रयुक्तत्वम् अपि अस्मिन्नेव स्थले पर्यवस्यति इत्येवम् आशयः। अत्र अग्रे विशेषतः स्पष्टीभविष्यत्येव अंशः। यत्र कलञ्जभक्षणम् अनिष्टसाधनम् इति वाक्यात् अनिष्टसाधनत्वाद् शाब्दबोधः तत्र तज्जन्यसम्बन्धनाशकालीन अभाव दशायाम् उक्तप्रयोगापत्तिवारणाय अनुमितिजन्येति नाशविशेषणम्। इदानीं सम्बन्धनाशकालीनमित्यस्ति अथवा पूर्वोक्तैरित्यमुदुक्तैरीत्या तादृशस्वप्रयुक्त अभावः इति वा स्वीक्रियतां। तत्र अग्रे अयं श्रमः भवति इति उक्त्वा एतत् अनुमितिजन्यत्वम् इत्यादीनां निवेशनम् अवश्यमपेक्षते इत्येवमत्र साध्यते। इदानीम् एतादृशमेव तत्र स्वीकार्यम् इत्येवम्। स्वप्रयुक्तम् इत्याद्युच्यते चेदपि तत्र दोषः भवत्येव। सम्बन्धनाशकालीनमित्युच्यते चेदपि दोषो भवत्येव। अतः अनुमितिजन्यत्वम् इत्यादिकमपि तत्र अपेक्षते। कथं स्थितिः कीदृशी इति चेदुच्यते यत्र कलञ्जभक्षणम् अनिष्टसाधनम् इति वाक्यात् अनिष्टसाधनत्वाद् शाब्दबोधः। कस्यचित् पुरुषस्य कलञ्जभक्षणम् अनिष्टसाधनम् इत्येवं रूपेण शाब्दबोधो जातः। आप्तः उक्तवान् कलञ्जभक्षणम् अनिष्टसाधनम् इत्येवं। तादृश आप्तवाक्यादनन्तरं तत्र अनिष्टसाधनत्वबोधो जातः अस्ति इति कृत्वा सः पुरुषः ततः निवर्तते। कलञ्जभक्षणरूपकर्मणः निवर्तते इत्येवमस्ति स्थितिः। तर्हि अत्र सम्बन्धनाशः वर्तते। पूर्वं सः भक्षयन्नासीत्, इदानीं कलञ्जभक्षणमनिष्टसाधनम् इति शाब्दबोधादनन्तरं न भक्षयति इत्येवं स्वीकुर्मः।
तत्रापि तादृशशाब्दबोधः अनिष्टसाधनत्वादिशाब्दबोधः यः वर्तते, अयं शाब्दबोधः कारणीभूतः यः कारणताविच्छेदिकीभूतः यः सम्बन्धः तन्नाशयति। पूर्वमेव अस्माभिर्दृष्टं प्रतिबन्धकसद्भावः यदि वर्तते प्रतियोगिसत्त्वस्य अभावसम्बन्धनाशकत्वादित्येवं। तर्हि अनिष्टसाधनत्वादिज्ञानं वर्तते। तर्हि कलञ्ज भक्षणं मदिष्टसाधनमिति सामान्यतः तादृश अप्रामाण्यं तत् आक्षेपति इति। अतः अनिष्टसाधनत्वादि शाब्दबोधः यः वर्तते एतत् अप्रामाण्यज्ञान आक्षेपः इति न क्षन्तव्यः। बलवदनिष्ठ अनुबन्धित्वज्ञानरूपप्रतिबन्धकसम्पादनं तेन क्रियते। तादृशबलवदनिष्ठ अनुबन्धित्वरूपप्रतिबन्धकसम्पादनम् अनेन क्रियते इत्येवमस्ति स्थितिः। तादृशप्रतिबन्धः शाब्दबोधेन भवति इति कृत्वा प्रतिबन्धज्ञान नाम द्वेषबलवत्तादशानां बलवदनिष्ठ अनुबन्धित्वरूपांशे पर्यवस्यति इति प्रतिबन्धो भवति, प्रवृत्तेः प्रतिबन्धो भवति इति कृत्वा प्रतिबन्धकभावः बलवदनिष्ठ अनुबन्धित्वज्ञानाभावः तादृश अभावनिष्ठकारणतावच्छेदिकीभूतसम्बन्धः यः स्वरूपसम्बन्धः तादृशस्वरूपसम्बन्धः प्रतियोगिसत्त्वेन नाश्यते। प्रतियोगि अनिष्टसाधनत्वादिशाब्दबोधः तेन अयं सम्बन्धः नाशितः। अतः तादृशशाब्दबोधजन्यः यः सम्बन्धनाशः तत्प्रयुक्तः यः प्रवृत्त्यभावः नाम शाब्दबोधात् अनन्तरं प्रतिबन्धज्ञानं सम्पन्नमस्ति इति कृत्वा प्रतिबन्धकाभावस्य कारणीभूतस्य विघटनं जातं, सामग्र्याः विघटनं जातम् इति कृत्वा प्रवृत्त्यभावः प्रयुक्तः। तादृशप्रवृत्त्यभावः इदानीं वर्तते पुरुषस्य कस्यचित्। तद्दशायामपि अयं प्रयोगः स्यात् न कलञ्जं भक्षेदित्युक्तप्रयोगः आपद्येत। किमर्थम् इति चेत् तत्र स्वविषयक तादृश निवर्तनाप्रयुक्त अभावप्रतियोगित्वम् अभावप्रतियोगित्वं मदुक्तरीत्या निवर्तनाप्रयुक्त अभावप्रतियोगित्वं तु वर्तते एव। प्रयुक्तत्वमिति निवेश्यते चेदपि निवर्तनाप्रयुक्त अभावप्रतियोगित्वम् अस्ति एव। कश्चित् उक्तवान् शाब्दबोधो जातः इत्येवम् उक्तं किल, तत्रापि काचन निवर्तना अस्ति इत्येवम्। अथवा वैदिकी निवर्तना वा स्वीक्रियताम्। प्रयुक्तः तादृशनिवर्तनाप्रयुक्तः यः अभावः तादृश अभावप्रतियोगित्वं तु अस्ति इत्येवं रूपेण तत्र किं स्यात् शब्द अबाधितार्थबोधकत्वात् प्रयोगस्य प्रामाण्यमापद्येत इत्येवं। सम्बन्धनाशकारीनमिति यत् पूर्वनिवेशितं तदस्ति चेदपि भवत्येव, यतोहि तादृशस्वविषयकज्ञानविशेषजन्य नाम स्वसम्बन्धि अत्र स्वविषयकज्ञानविशेषजन्य इत्यादि निवेशनम् अग्रे गत्वा भविष्यति। तर्हि इदानीं तावत् तादृश अनुमितिस्थाने स्वसम्बन्धि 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 यत्किञ्चित् ज्ञानं नाम स्वजन्यं यद् किञ्चित् ज्ञानं तादृशज्ञानजन्य स्वनिरूपितकारणतावच्छेदिकीभूतसम्बन्धनाशिकालीन अभावप्रतियोगित्वमित्युच्यते चेदपि प्रकृतस्थले इदानीं दोषः अस्ति एव। अतस्तद्वारणार्थम् अनुमितिजन्यत्वं सम्बन्धनाशे निवेशनीयम्। यः कारणताविच्छेदिकीभूतसम्बन्धनाशः सः अनुमितिजन्यः अपेक्षते, एतादृशशाब्दबोधजन्यः। प्रकृते च यः सम्बन्धनाशः सः शाब्दबोधजन्यः वर्तते, अनुमितिजन्यो नास्ति इत्येवं रूपेण सम्बन्धः बाधितः अस्ति इति कृत्वा सम्बन्धबाधात् बाधितार्थबोधकत्वात् अप्रामाण्यम् उपपादयितुं शक्यते इत्येवम् अभिप्रायः अत्र वक्तुं शक्यते। तत्र पूर्वं पुनः निवर्तनायाः आरभ्य प्रवृत्तिपर्यन्तं सम्बन्धः वक्तव्यः। युष्माभिर्मध्ये शाब्दबोधः आनीतः, तत्र निवर्तनान् द्वारीकृत्य कथम् अत्र सम्बन्धः वक्तुं शक्यते? निवर्तनान् द्वारीकृत्य इति न, निवर्तनातः आरभ्य शाब्दबोधं द्वारीकृत्य कथं सम्बन्धः वक्तुं शक्यते इति प्रश्नः स्यात्। यतोहि अस्माभिः मध्ये एव आरम्भः न क्रियते किल,
यत्किञ्चित् ज्ञानजन्य अनुमिति इत्यादि वक्तुं न शक्यते। स्वविषयकज्ञानविशेषजन्य ज्ञानजन्य इत्येवमुच्यते चेत् ज्ञानपदेन शाब्दबोधोऽपि स्वीक्रियेत। अतः अनुमितिशब्दः अपेक्षते इति वक्तव्यम्। तत्र स्वं निवर्तनाविषयकज्ञानविशेषजन्यः शाब्दबोधः इति वक्तुं शक्यते वा इति चेत् वक्तुं शक्यते, श्रमः नास्ति। किमर्थमिति चेत् तादृशनिवर्तनाविषयकज्ञानविशेषः अस्ति हेतुज्ञानं। तज्जन्यमित्यस्य तत्प्रयुक्तमित्येवम् अर्थं स्वीकृत्य शाब्दबोधोऽपि वक्तुं शक्यते मिगस्ति। तत्रापि निवर्तनाविषयकज्ञानविशेषः इत्यनेन तादृश हेतुज्ञानमित्यादिकमपि स्वीकर्तुं शक्यते। हेतुज्ञानप्रयुक्तः अयं शाब्दबोधः अस्ति। तादृशहेतुज्ञानमस्ति इति कृत्वैव आप्तेन तादृशं वाक्यं प्रयुक्तमस्ति इति कृत्वा एवं रूपेण कलञ्जभक्षणमनिष्टसाधनमिति शाब्दबोधो जातः इत्यपि निरूपयितुं शक्यते। अतः निवर्तनप्रभृति एव अत्र आरम्भः क्रियते चेदपि अनुमितिशब्दस्थाने ज्ञानशब्दः निवेश्यते चेत् अयं दोषो भवति इति कृत्वा अनुमितिशब्दः तत्र निवेशनीयः, अनुमितिजन्यत्वम् इति वक्तव्यं भवति एवम्। अथवा पूर्वोक्तरीत्या स्वप्रयुक्त अभावप्रतियोगित्वं, स्वप्रयुक्तसम्बन्धनाशकालीन अभावप्रतियोगित्वं। कारणतावच्छेदकीभूत तादृशप्रवृत्तिनिरूपितकारणतावच्छेदकीभूतसम्बन्धनाशकालीनः यः स्वप्रयुक्तः अभावः तत्प्रतियोगित्वम् इत्युच्यते चेत् पूर्वोक्तदोषः अस्ति। अतस्तद्वारणार्थं सम्बन्धनाशे अनुमितिजन्यत्वमित्यपि निवेशनीयम्। तर्हि स्वविषयकज्ञानविशेषजन्य अनुमितिजन्य स्वनिरूपितकारणतावच्छेदकीभूतसम्बन्धनाशकालीन अभावप्रतियोगित्वमित्येवं रूपेण अर्थः पर्यवस्यति। तर्हि आहत्य स्वविषयक अभावप्रतियोगित्वम् इति यदि उच्यते, दैववशसम्पन्नप्रवृत्तिसामग्र्यत्यन्ताभावकाले न कलञ्जं भक्षेत् इति प्रयोगः आपद्येत। अतः प्रवृत्तिनिरूपितकारणतावच्छेदकीभूतसम्बन्धनाशकालीनः यः स्वप्रयुक्तः अभावः तादृश अभावप्रतियोगित्वमित्येवं तत्र वक्तव्यं भविष्यति इति। अथवा स्वप्रयुक्त इत्युच्यते चेदपि अत्रैव पर्यवस्यते अन्ततो गत्वा। तत्र स्वप्रयुक्तनिवर्तनाप्रयुक्तः अभावो नास्ति इति कृत्वा वारणं कर्तुं शक्यते। इत्येवम्। अनन्तरं पुनः तादृश स्वप्रयुक्तः यः एतत्कालिकः अभावः किं स्वनिरूपितकारणतावच्छेदकीभूतसम्बन्धनाशकालीनः अभावः एतत् कलञ्जभक्षणमनिष्टसाधनम् इत्येवम्। तत्र निवर्तनाप्रयुक्तो नाम तादृशनिवर्तनविषयीभूत इत्येवं रूपेण अर्थः। निवर्तनविषयत्वमिति निवर्तनप्रयुक्तत्वमित्यपि वक्तुं शक्यते अन्यस्मिन् स्थले, परन्तु इदानीं सामान्यतः स्वनिरूपितकारणतावच्छेदकीभूतसम्बन्धनाशकालीन तादृशनिवर्तनविषयीभूत अभावप्रतियोगित्वमित्येवम् उच्यते चेत् तत्र पुनः दोषः अस्ति इति कृत्वा अनुमितिजन्यत्वं सम्बन्धनाशे देयम् इत्यपि अत्र विशेषः दृष्टः। तदुत्तरकाले स्वविषयकज्ञानविशेषजन्यत्वम् अनुमितौ यद्विशेषणमस्ति तस्य का अपेक्षा? अनिष्ट अन्वयव्यतिरेक अनुविधायित्वादि हेत्वन्तरज्ञानजन्य अनिष्टसाधनत्वानुमितिजन्य सम्बन्धनाशकालीन प्रवृत्त्यभावदशायां तादृशप्रयोगापत्तिवारणाय स्वविषयिकेत्यादि। इदानीम् अनिष्ट अन्वयव्यतिरेकानुविधायित्वादि हेत्वन्तरज्ञानजन्य अनिष्टसाधनत्वानुमिति अनुमितिः तथैव स्वीक्रियते, परन्तु अनिष्ट अन्वयव्यतिरेक अनुविधायि त्वादि हेत्वन्तरज्ञानेन अनिष्टसाधनत्वम् अनुमीयते। कः अर्थः? कश्चित् पुरुषः स्वयमेव चिन्तयति कलञ्जभक्षणं क्रियते चेत् किं भवति, अनिष्टं किञ्चित् भवति। लौकिकं किञ्चित् अनिष्टं स्वीक्रियताम्, यतोहि वैदिकमनिष्टं तद् अनुमातुमपि न शक्यते इति स्थितिरस्ति, शब्दैकगम्यं तत्। तस्मात् लौकिकं किञ्चित् तस्य अनिष्टं जातमस्ति। अतः यदा यदा मया कलञ्जभक्षणं क्रियते
मम अनिष्टं भवति। कलञ्जभक्षणं न क्रियते तर्हि अनिष्टं न भवति। इत्येवम् अनिष्ट अन्वयव्यतिरेक अनुविधायित्वं। नाम अनिष्ट अन्वये सति न न एतत् सति कलञ्जभक्षणे सति अनिष्टं भवति, कलञ्जभक्षणाभावे अनिष्टं किञ्चित् न भवति इत्येवम्। तादृश अनिष्ट अन्वयव्यतिरेक अनुविधायित्वमस्ति। नाम अनिष्टान्वयव्यतिरेकसम्बन्धि अन्वयव्यतिरेकशालित्वम् अस्य वर्तते, कलञ्जभक्षणस्य वर्तते। अनिष्ट अन्वयव्यतिरेकप्रयोजक अन्वयव्यतिरेकशालित्वम् एव अनिष्ट अन्वयव्यतिरेक अनुविधायित्वं। तादृशहेत्वन्तरज्ञानेन किं स्वीक्रियते? कलञ्जभक्षणे अनिष्टसाधनत्वम् अनुमीयते। तर्हि अनुमितिजन्य तादृश अनुमितिजन्य प्रवृत्तिकारणे निरूपितकारणतावच्छेदिकीभूतसम्बन्धनाशः अनुमितिजन्यः नाशः तत्कालीन अभावप्रतियोगित्वम् अत्र अबाधितम्। किञ्च अत्र निवर्तनाविषयीभूतः अपि अयमभावः अस्ति। निवर्तनाविषयीभूतः अपि अयमभावः सम्भाव्यते इति कृत्वा तादृशनिवर्तनाविषयीभूतः अनुमितिजन्य स्वनिरूपितमित्यादिरीत्या अत्र वक्तुं शक्यते इति कृत्वा पूर्वोक्तरीत्या अत्र पुनः प्रयोगः आपद्येत। यः पुरुषः स्वयमेव अनिष्टान्वय व्यतिरेक अनुविधायित्वादिरूपहेत्वन्तरेण अनिष्टसाधनत्वम् अनुमाय कलञ्जभक्षणान् निवर्तते। तस्मिन्नपि स्थले निवर्तिविषयीभूतः तादृश अनुमिति जन्य स्वनिरूपितकारणतावच्छेदभूतसम्बन्धनाशकालीन अभावप्रतियोगित्वसंसर्गः वर्तते इति कृत्वा तेन सम्बन्धेन अत्र किं स्यात् अन्वयः स्यात्। अतस्तद्वारणार्थं नाम तादृशप्रयोगः स्यात्। अन्वयस्य बाधितत्वाभावात् अयं प्रयोगः प्रामाणिकः स्यात्। अतस्तद्वारणार्थं तत्र किं वक्तव्यं भवति इति उक्तं स्वविषयके इति। तादृशप्रयोगापत्तिवारणाय स्वविषयके इति। अनुमितौ स्वविषयकज्ञानविशेषजन्यत्वम् इत्येवं निवेश्यते। तत्र निवर्तनाविषयकज्ञानविशेषजन्य इयमनुमितिर्नास्ति। अनिष्टसाधनत्वानुमितिर्यद्यपि वर्तते, परन्तु अनिष्ट अन्वयव्यतिरेक अनुविधायित्वरूप हेत्वन्तरजन्यानुमितिरस्ति। निवर्तनाविषयकज्ञानविशेषजन्य अनुमितिर्नास्ति इत्येवं रूपेण अत्र अभिप्रायः द्योतितो भवति। अन्ततो गत्वा स्वप्रयुक्तः यः अभावः इत्यत्रैव पर्यवस्यति। पूर्वं मया यदुक्तं स्वप्रयुक्तः अभावः इत्यत्र पर्यवस्यति। स्वप्रयुक्तत्वं स्वीकृत्य स्वविषयत्वम् इत्यदि उच्यते तर्हि अयं सर्वोऽपि दोषो भवति। स्वप्रयुक्तत्वम् इत्यपि कीदृशप्रयुक्तत्वम् इत्येवं रूपेण चिन्त्यमाने एतादृशरूपेणैव प्रयुक्तत्वं तत्र अङ्गीकर्तव्यं भवति इत्येवम् अभिप्रायः तत्र द्योतितो भवति इति। इत्येवं तत्र मया मध्ये इयं कोटिरारब्धः। स्वप्रयुक्तत्वमित्यनेनैव प्रथमस्थले वारयितुं शक्यते। दैववशसम्पन्नप्रवृत्तिसामग्र्यत्यन्ताभावकालीनप्रवृत्तिभावदशायाम् अत्र वक्तव्यश्चेत् अबाधितसम्बन्धः कः वक्तुं शक्यते? यतोहि सम्बन्धश्चिन्त्यते, प्रकारः तेन सम्बन्धेन विशेष्ये घटते इति वक्तव्यम्। निवर्तना अत्र कृतो आनीयते चेत् स्वविषय निवर्तनाविषयीभूतः यः भावः तत्प्रतियोगित्वमिति वक्तव्यम्। तद्वारणार्थं सम्बन्धनाशकालीन इत्यस्य का अपेक्षा अस्ति? स्वप्रयुक्तत्वम् इति उच्यते चेदपि तत्र वारणं भवति इति मया उक्तं मध्ये। स्वप्रयुक्तत्वम् इत्युच्यते चेदपि वारणं सत्यं भवति, परन्तु प्रयुक्तत्वमपि कीदृशं प्रयुक्तत्वम् इति पुनः विचारणीयमेव भवति। यतोहि प्रयुक्तत्वम् अनेकविधया सम्भाव्यते। तत्रापि पुनः प्राग्जन्मनि निवर्तनाज्ञानमासीत्, तत्प्रयुक्तः अभावः इदानीमत्र वर्तते। अथवा पूर्वं तत्र उक्तम् ईश्वरीय इच्छा एव तत्र निवर्तन इत्येवम्। ईश्वरीय इच्छावशादेव तस्य इदानीं कलञ्जभक्षणात् दैववशसम्पन्नमित्येव उक्तम् इति तथा वदामश्चेदपि पुनः प्रयुक्तत्वं घटते इत्येवं कथञ्चित् तत्र उक्त्वा एतादृश अंशः तत्र समर्थनीयः भवति इत्येवम्। स्वविषयकज्ञानविशेषजन्य अनुमितिजन्य स्वनिरूपितकारणतावच्छेदिकीभूतसम्बन्धनाशकालीन अभावप्रतियोगित्वरूपसंसर्गः एव तत्र ग्राह्यः।
दलसार्थक्यमपि अस्माभिः सर्वांशे दृष्टम्। अत्र निरुक्तसम्बन्धेन निवारणाप्रयोज्य अभाववर्तमानतादशायां तादृशप्रयोगापत्तिः अतः स्वविषयकज्ञानमपि स्वध्वंस असमानकालीन स्वज्ञानोपधेयमेव विशिष्य तत्तद्व्यक्तित्वेन प्रविष्टमिति ज्ञापनाय विशेषपदम्। विशेषपदस्य ज्ञानविशेषजन्य इत्यत्र विशेषपदस्य सार्थक्यमुच्यते। निरुक्तसंसर्गेण नाम पूर्वमेव उक्तः यः स्वविषयकज्ञानविशेषजन्य इत्यादि यः संसर्गः निवारणाप्रयोज्य अभाववर्तमानता दशायां यः एतद्वाक्यं श्रुत्वा न कलञ्जं भक्षयेदिति वाक्यं श्रुत्वा कलञ्जभक्षणात् कश्चित् पुरुषः निवृत्तः तत्कालेपि पुनः अयं प्रयोगः स्यात्। किमर्थं स्वविषयकज्ञानविशेषजन्य अनुमितिः तादृश अनुमितिजन्यः यः प्रवृत्ति तादृशकारणतावच्छेदिकभूतसम्बन्धनाशः तत्कालीनः अभावः तादृश प्रयुक्त अभावप्रतियोगित्वम् अत्र कृतोऽस्त्येव। सम्बन्धः अबाधितः अस्ति, प्रयोगः प्रामाणिकः स्यात् इत्येवं चेत् तत्र उच्यते तादृशप्रयोगापत्तिः। अतः स्वविषयकज्ञानं कीदृशं ग्राह्यं? स्वध्वंस असमानकालीन स्वज्ञानोपधेयमेव ग्राह्यम्। प्रथमस्वपदं प्रवृत्तिकारणतावच्छेदिकीभूत तत्तत्सम्बन्धपरं, द्वितीयस्वपदं तु पूर्वलिङ्गादि तत्तद्व्यक्तिपरम् इत्येवम्। तत्र स्वध्वंसकालीन इत्यस्य प्रवृत्तिकारणतावच्छेदिकीभूतसम्बन्धः स्वशब्देन ग्राह्यः। तादृशसम्बन्धध्वंस असमानकालीनं यत् स्वज्ञानोपधेयं लिङ्गादि तत्तद्व्यक्तिज्ञानेन उपधेयं यत् स्वविषयकज्ञानं निवर्तनाविषयकज्ञानम् इत्येवं। प्राक् प्रवर्तनास्थले यथा निरूपणं कृतं तद्वदेव अत्रापि निरूपणं भवति। नाम कः अर्थः? सम्बन्धध्वंसात् पूर्वकाले असमानकाले सम्बन्धध्वंस यदा नासीत्, असमानकाले नाम कः अर्थः? सम्बन्धध्वंसः यदा नोत्पन्नः ततः पूर्वस्मिन् काले इत्येव अर्थः पर्यवस्यति। ध्वंसः सामान्यतः उत्पन्नश्चेत् सः पुनः न नश्यति। तर्हि तद् असमानकालो नाम कः भवति? ध्वंसोत्पत्तेः पूर्वकालः एव भवति। अतः तादृशसम्बन्धस्य यः नाशः, कारणतावच्छेदिकीभूतसम्बन्धस्य यः नाशः नाम कः? प्रतिबन्धात् पूर्वम् इत्येवं वक्तव्यम्। तादृशसम्बन्धनाशात् पूर्वकाले एव लिङ् शब्देन निवर्तनायाः ज्ञानम् अपेक्षते। कदा निवर्तनायाः ज्ञानम् अपेक्षते? स्वज्ञानोपधेयं तत्तल्लिङ्गा उपधेयं यज्ञानम् इत्येव। अतः प्रवृत्ति कारणतावच्छेदिकीभूतः यः सम्बन्धः तादृशसम्बन्धस्य उत्पत्तेः पूर्वं नाम प्रतिबन्धः तेन न सम्पादितः एतावता। नाम कलञ्जभक्षणादिषु प्रवृत्तिरस्ति इत्येवं, प्रवृत्तिसामग्र्यभावः न सम्पादितः, प्रवृत्तिरस्ति इत्येवं स्थितिः। प्रवृत्तिरस्ति नाम प्रवृत्तिः तस्य अभिप्रेता एव वर्तते इत्येव। अनिष्टसाधनत्वाद्यनुमितिः न सञ्जाता अथवा अन्यत् किञ्चित् न जातमिति तादृशी स्थितिरस्ति। सामग्री वर्तते इत्येवं स्थितिः। सामग्री वर्तते नाम सम्भावना अस्ति इत्येवं स्थितिः। तस्याम् अवस्थायाम् असमानकालीन नाम तादृशी अवस्था। तस्याम् अवस्थायां यत् लिङ्गादिज्ञानेन उपधेयं निवर्तनाज्ञानं तादृशमेव अत्र निविष्टम् इत्येवं वक्तव्यम्। प्रकृतस्थले निवारणप्रयोज्य अभावः वर्तते, तर्हि तत्र तादृशध्वंस असमानकालीनं स्वज्ञानोपधेयं नास्ति, निवर्तनाज्ञानं नास्ति, अपि तु ध्वंससमानकालिकमेव निवर्तनाज्ञानमस्ति इति कृत्वा तादृशध्वंससमानकाले एव लिङ्शब्देन निवर्तनाज्ञानम् अत्र सम्पाद्यमानमस्ति इति कृत्वा अत्र सम्बन्धः बाधितः अस्ति इति वारणं कर्तुं शक्यते इति। अतः विशिष्य तत्तद्व्यक्तित्वेन प्रविष्टम्। किमर्थं तत्तद्व्यक्तित्वेन इति चेत् पूर्वमपि तेन लिङ्शब्दः श्रुतः, यतोहि निवारणाप्रयोज्य अभाववर्तमानः इति चेत् सः पूर्वम् एकवर्षात् पूर्वमेव न कलञ्जं भक्षयेत् इति वाक्यं श्रुतवान्, निवृत्तः अस्ति इत्येवं स्थितिः। लिङ् ज्ञानोपधेय निवर्तनाज्ञानं स्वध्वंस असमानकालीनमेव आसीत् इति कृत्वा
अतः तत्तद्व्यक्तित्वेनैव तत्र प्रवेशनीयं भवति। सम्यगस्ति। एतत्कालिकप्रवृत्तिध्वंस इत्येवं तत्तद् एतत्कालिकं यत् इदानीं प्रयुज्यमानं यद् लिङ् तज्ज्ञानोपधेयं निवर्तनाज्ञानं सुध्वंस असमानकालीनम् अपेक्षते इत्येवम्। इत्येवं रूपेण अतः तत्तद्व्यक्तित्वेन इत्यादि निरूपितम्। अतः अयमंशः विशेषतः द्योतनीयः अस्ति इति कृत्वा तत्र ज्ञापनाय विशेषपदं दत्तम्। अत्र प्रथमस्वपदं प्रवृत्तिकारणतावच्छेदिकीभूत तत्तत्सम्बन्धपरं दृष्टमिदानीं द्वितीयस्वपदं तु पूर्वलिङ्गादि तत्तद्व्यक्तित्वम्। अत्र तत्तच्छब्दस्यापि सार्थक्यम् इदानीमेव अस्माभिः दृष्टमस्ति। अन्यथा पूर्वमपि एकवर्षात् पूर्वमपि लिङ् ज्ञानं तस्य अस्ति, तदादाय पुनः दोषः स्यात्, अतस्तद्वारणार्थमेवम् उच्यते। तेन निरुक्तसम्बन्धध्वंस असमानकालीन लिङ्गादिज्ञानोपधेय हेतुज्ञानजन्य अनुमितिजन्येत्यादि फलितः अर्थः। एतादृशरूपेण अस्माभिः परिष्कारः कृतः इति। अतः निरुक्तसम्बन्धध्वंस कालीनं यद् लिङ्गादिज्ञानोपधेयं हेतुज्ञानं तादृशहेतुज्ञानजन्य अनुमितिजन्य इत्यादि फलितः अर्थः स्पष्टः एव अस्ति। एवञ्च अनुमितित्वस्य विशिष्य अप्रवेशेऽपि न क्षतिः। अत्र पूर्वम् अनुमितित्वं देयम्, अन्यथा कलञ्जभक्षणम् अनिष्टसाधनम् इति वाक्यात् यत्र अनिष्टसाधनत्वादिशाब्दबोधः तादृशस्थले पुनः शब्दप्रयोगः आपद्येते इत्युक्तमासीत्। इदानीम् अपेक्षा नास्ति। किमर्थम् इति चेत् निरुक्तसम्बन्धध्वंस असमानकालीन लिङ्गादिज्ञानोपधेय हेतुज्ञानं लिङ्गादिज्ञानोपधेयहेतुज्ञानं कलञ्जभक्षणमनिष्टसाधनमित्यादि न भवति किल। अत्र सम्बन्धे पूर्वमेव किं प्रविष्टम् अस्माभिः, तादृशसम्बन्धध्वंस असमानकालिकं यत् लिङ्गादिज्ञानेन उपधेयं हेतुज्ञानं, शाब्दबोधं प्रति हेतुज्ञानमित्यादिकं कारणं नास्ति इति कृत्वा हेतुज्ञानजन्यज्ञानम् इति निवेश्यते चेदपि अनुमितिरेव सा भवति, शाब्दबोधो न भवति। अतः अनुमितित्वस्य प्रवेशः कर्तव्यः इत्यपि निर्बन्धः नास्ति। अनुमितित्वं निवेश्य शाब्दबोधः यः वारितः अस्ति तत् हेतुज्ञानजन्यत्वमित्यनेनैव लिङ्गादिज्ञानोपधेय हेतुज्ञानजन्यत्वमित्यनेनैव वारयितुं शक्यते। अतः अनुमितित्वस्य विशेषतः प्रवेशः न क्रियते चेदपि चलति इति। तत्सिद्धं निवारणारूपस्य लिङ्गर्थस्य अनेन सम्बन्धेन आख्यातार्थकृतावन्वयः इति। सम्यगस्ति। अनेन अन्यः सम्बन्धः उक्तः, तेन सम्बन्धेन अन्वयः। नैपदन्तु स्वार्थस्य अभावस्य प्रतियोगितासंसर्गेण आख्यातार्थकृतौ अन्वय अनुवादकं सत् लिङ्गाद्यर्थतात्पर्यग्राहकमिति सर्वमनाकुलम्। अयमंशः पूर्वम् अस्माभिर्दृष्टः। नै शब्दः स्वार्थमुपस्थापयन् तात्पर्यग्राहको भवति नै शब्दः। अतः स्वार्थस्य अभावस्य स्वशक्यार्थस्य अभावस्य प्रतियोगितासंसर्गेण आख्यातार्थकृतौ अन्वयानुवादकं सत्। नाम नयर्थः अभावः प्रतियोगितासम्बन्धेन आख्यातार्थकृतौ अन्वेति, एवं पुनः सम्बन्धविशेषे तात्पर्यग्राहकमपि भवति, किञ्च लिङ्गाद्यर्थतात्पर्यग्राहकमपि भवति इत्यंशत्रये। स्वार्थस्य प्रतियोगितासंसर्गेण आख्यातार्थकृतौ अन्वयः अस्ति, लिङ्गाद्यर्थतात्पर्यग्राहकमपि भवति। अत्र लिङ्गर्थः निवारण एव ग्राह्ये इत्यस्मिन् अंशे तात्पर्यग्राहकोऽपि भवति। सम्बन्धविशेषे अभावः प्रवेशनीयः इत्यस्मिन्नपि अंशे तात्पर्यग्राहको भवति इत्येवं सर्वम् अनाकुलम् इत्येवम् अंशः अस्माभिः दृष्टः। तदुत्तरकाले व्याख्यानमस्ति, तद् अग्रिमकक्षायां पश्यामः। नमस्कारः।